मम प्रियाः देशवासिनः नमस्कारः। यदाहं मन की बात इति प्रसारयामि तदा एवं प्रतीयते यथा भवतां मध्ये भवतां कुटुंब सदस्य रूपेण उपस्थितोऽस्मि। अस्मदीयानि लघु लघूनि वृत्तानि यानि अन्योन्यं किंचित् शिक्षेरन् जीवनस्य च कटुमधुरानुभवाः ये हि आकण्ठं जीवितुं प्रेरणारूपाः भवेयुः। अस्तु, इदमेवास्ति मन की बात। अद्य ऐषमः जान्युआरी मासस्य अन्तिमः दिवसः। किं भवन्तः अपि मामिव इदं विचारयन्ति यत् सद्यः कतिपयेभ्यः एव दिनेभ्यः प्राक् तु एकविंशोत्तर-द्विसहस्रतममिदं वर्षम् आरभत। नैवं प्रतीयते यत् पूर्णः जान्युआरी मासः व्यतीतः। एषा एव कालगतिः इत्युच्यते। कतिपयदिनपूर्वीयम् एवेदं वृत्तम् इति प्रतीयते यदा वयं परस्परं शुभकामनाः प्रकटयन्तः आस्म। ततः परं वयं लोहड़ी, मकर संक्रांति, पोंगल, बिहु इत्युत्सवान् आमानितवन्तः। देशस्य पृथक् पृथक् अंशेषु इमे उत्सवाः सोत्साहम् आमानिताः। जान्युआरी मासे 23 दिने वयं नेतुः सुभाष चंद्र बोस वर्यस्य जन्मदिनं पराक्रम दिवसत्वेन आयोजितवन्तः। तथा च एतन्मासीये 26 दिने गणतंत्र दिवसस्य भव्यं सामूहिकं प्रयाणमपि अवलोकितवन्तः। संसदः संयुक्त सत्रस्य राष्ट्रपति महोदय द्वारा विहित संबोधनानन्तरं आयव्यय पत्रक सत्रमपि आरभत। एतेषु सर्वेषु सत्सु अन्यतमं कार्यमेकं सम्पन्नं यस्य प्रतीक्षां वयम् आतुरतया कुर्मः। एतदस्ति पद्म पुरस्काराणाम् उद्घोषणम्। राष्ट्रेण असाधारण कार्यं कुर्वाणाः जनाः तेषाम् उपलब्धीनां मानवतां प्रति तेषां च योगदानस्य कृते सम्मानिताः। वर्षेऽस्मिन् पुरस्कार प्रापकेषु अपि ते जनाः समावेशिताः सन्ति ये हि विभिन्नेषु क्षेत्रेषु प्रशस्ततरं कार्यं कृतवन्तः। स्वीय कार्यैः कस्यचित् जीवनं परिवर्तितवन्तः, देशं च अग्रे नीतवन्तः। अर्थात् भूतलीय स्तरेण कार्यं कुर्वताम् अनसंग हीरोज इति अनभिज्ञातानां नायकानां कृते पद्म सम्मान प्रदानस्य या परंपरा देशेन कतिपय वर्षेभ्यः प्राक् आरब्धा सा ऐषमः क्रमेऽपि सन्धारिता अस्ति। साग्रहं भवतः सर्वान् निवेदयामि यत् एतेषां जनानां विषये तेषां च योगदान विषये अवश्यम् अवगच्छन्तु। कुटुम्बे च तेषां विषये चर्चां कुर्वन्तु। अवलोकयन्तु। सर्वेपि एवं विधिना कियतीं प्रेरणाम् अवाप्स्यन्ति। मासेऽस्मिन् क्रिकेट क्रीडाङ्गणात् शुभा वार्ता अधिगता। अस्माकं क्रिकेट दलेन प्रारम्भिक काठिन्यानन्तरं भद्र प्रदर्शनं विधाय ऑस्ट्रेलिया देशे श्रृंखला विजिता। अस्माकं क्रीडकानां कठिनः श्रमः अथ च समेकित प्रयासः प्रेरणास्पदं विद्येते। अत्रान्तरे देहल्यां मासेऽस्मिन् 26 दिने त्रिवर्णध्वजस्य अपमानेन राष्ट्रं दुःखितमपि सञ्जातम्। अस्माभिः भाविकालः नवीनाशया नवीनतया च युक्तः विधातव्यः। अस्माभिः गतवर्षे असाधारण संयमस्य साहसस्य च परिचयो दत्तः। अस्मिन् वर्षेऽपि कठोर परिश्रमं विधाय निज संकल्पस्य सिद्धिः करणीया। अस्माकं राष्ट्रम् इतोपि जवीयस्या गत्या अग्रे नेतव्यम्। मम प्रियाः देशवासिनः, अस्य वर्षस्य आदौ एव कोविड संक्रमणं विरुद्ध संघर्षः प्रायेण एक वर्षात्मकः सञ्जातः। यथा कोरोना संक्रमणं विरुद्ध भारतस्य संघर्षोदाहरणम् अविद्यत, तथैव अस्माकं वैक्सीनेशन प्रोग्राम इति सूच्यौषध कार्यक्रमः जगति विशेषत्वं सन्दत्ते। अद्य भारतं जगतः बृहत्तमं कोविड सूच्यौषधाभियानं सञ्चालयति। भवन्तो जानन्ति यत् इतोपि गौरवपूर्णं किमस्ति यद्वयं बृहत्तम सूच्यौषधाभियानेन सहैव जगति द्रुतगत्या नागरिकेभ्यः सूच्यौषधमपि
यच्छामः। केवलं 15 दिवसेषु भारतेन 30 लक्षाधिकेभ्यः कोरोना योद्धृभ्यः स्वास्थ्यकर्मिभ्यः च सूच्यौषधं सुलभायितम्। अपरत्र अमेरिका सदृशेन समृद्ध देशेन 18 दिनेषु अथ च ब्रिटेन देशेन 37 दिनेषु इदं कार्यं विहितम्। सखायः, भारते निर्मितं सूच्यौषधं भारतस्य आत्मनिर्भरतायाः प्रतीकं तु अस्त्यैव भारतस्य आत्मगौरवस्य अपि प्रतीकमस्ति। नमो ऐप् इत्यस्मिन् चरिष्णुतन्त्रे उत्तरप्रदेशस्य भ्राता हिमांशु यादवः अलिखत् यत् मेड इन इंडिया वैक्सीन इति भारत निर्मित सूच्यौषधेन मनसि नूतनः आत्मविश्वासः आगतः। मदुरैतः कीर्ति महोदया लिखति यत् तस्याः अनेकानि वैदेशिक मित्राणि तस्यै सन्देशं विलिख्य भारताय धन्यवादं यच्छन्ति। कीर्तिवर्यायाः मित्रैः तस्यै लिखितं यत् भारतेन यथा कोरोनां विरुध्य सञ्जायमाने संघर्षे जगतः साहाय्यं कृतं, तेन तेषां मनस्सु भारतं प्रति सम्मानः समेधितः। कीर्ति महोदये देशस्य गौरवगानमिदं श्रुत्वा मन की बात कार्यक्रमस्य श्रोतारश्चापि गौरवमनुभवन्ति। सम्प्रति मयापि पृथक् पृथक् देशानां राष्ट्रपतिभ्यः प्रधानमन्त्रिभ्यश्च भारताय एतादृशाः सन्देशाः प्राप्यन्ते। भवद्भिरपि दृष्टं स्यात् यत् ब्राजीलस्य राष्ट्रपतिना ट्वीट सन्देशस्य माध्यमेन यथा भारतस्य धन्यवादो विहितः तद्दृष्ट्वा प्रत्येकं भारतवासी कियत् सुखम् अनुभूतवान्। नैक सहस्र किलोमीटर दूरात् जगतः दूर सुदूर कोणेभ्यः तत्तत् राष्ट्राणां निवासिनः रामायणस्य तत्प्रसंगं गूढतया जानन्ति, तेषां मनस्सु विपुल प्रभावो विद्यते। इयमस्ति अस्माकं संस्कृतेः विशेषता। सखायः, अस्मिन् सूच्यौषध कार्यक्रमे भवद्भिः अपरमेकं वृत्तं नूनं ध्यातं स्यात् यत् संकटकाले भारतं जगतः सेवां कर्तुं प्रभवति। यतोहि भारतम् अद्य औषधि निर्माणे, सूच्यौषध निर्माणे च सक्षमम् आत्मनिर्भरं च वर्तते। इदमेव विचारजातम् आत्मनिर्भर भारताभियानस्य अप्यस्ति। भारतं यावत् सक्षमं भविष्यति तावतीमेव मानवतायाः सेवां करिष्यति, तावान्नेव अधिको जगतो लाभो भविता। मम प्रियाः देशवासिनः, सर्वदेव भवतां बहूनि पत्राणि प्राप्यन्ते। नमो ऐप् अथ च माई गोव इत्यत्र भवतां सन्देश दूरभाष माध्यमेन वृत्तानि अवगन्तुम् अवसरं प्राप्नोमि। एतेषु एव सन्देशेषु अन्यतमः एतादृशः अपि सन्देशः अस्ति, तेन मम ध्यानम् आकृष्टम्। अयं सन्देशः भगिन्या प्रियंका पाण्डेय महाभागायाः अस्ति। 23 वर्षीया पुत्री प्रियंका हिंदी साहित्यस्य छात्रा अस्ति, अथ च बिहारे सिवान नगरे निवसति। प्रियंका महोदयया नमो ऐप् इत्यत्र लिखितं यत् सा देशस्य 15 देशाभ्यन्तरीण पर्यटन स्थलानां यात्रा विषयकेन मदीय प्रस्तावेन अतितरां प्रेरिता अभवत्। अतः एतन्मासे 1 दिनाङ्के सा अन्यतम स्थानार्थं प्रस्थिता। तत्स्थानम् अतितरां विशिष्टमासीत्। तत्स्थानमासीत् तस्याः गृहात् 15 किलोमीटर दूरं देशस्य प्रथम राष्ट्रपतेः डॉक्टर राजेंद्र प्रसाद महोदयस्य पैतृक निवासः। प्रियंका महोदया रोचकं वृत्तम् अलिखत् यत् निजदेशस्य महतीनां विभूतीनाम् अभिज्ञान दिशायां तस्याः अयं प्रथमः पदक्षेपः आसीत्। प्रियंका महोदया तत्र डॉक्टर राजेंद्र प्रसाद वर्येण लिखितानि पुस्तकानि अलभत, अनेकानि ऐतिहासिकानि चित्राणि अवाप्नोत्। वस्तुतस्तु प्रियंका महोदये भवत्याः अयम् अनुभवः अन्यान् अपि प्रेरयिष्यति। सखायः, एतद्वर्षतः भारतं स्वीय स्वाधीनतायाः 75 वर्षात्मकं समारोहम् अमृत महोत्सवम् आरप्स्यते। एवं सति अयं हि अस्माकं
तैः मानायकैः सम्बद्धानि स्थानीयस्थलानि अवगन्तुं भद्रतरः कालः अस्ति, येषां कारणात् वयं स्वातन्त्र्यम् अवाप्तवन्तः। सखायः, वयं स्वतन्त्रतान्दोलनस्य बिहारस्य च चर्चां कुर्मः तर्हि अहं नमो ऐप् इत्यत्र विहिताम् एकाम् अपरां टिप्पणीमपि चर्चितुम् इच्छामि। मुंगेरस्य निवासी जयराम विप्लवः तारापुर हुतात्म दिवस विषये अलिखत्। गतशताब्दस्य 32तमे वर्षे फेब्रुवरी मासस्य 15 दिने देशभक्तानां वृन्दस्य अनेकेषां वीराणां निर्ममतया हत्या आङ्ग्लैः कृता। तेषाम् एकमात्र अपराधः आसीत् यत् तैः वन्दे मातरं भारत मातुः जयघोषः च कृतः। एवं तेभ्यः हुतात्मवीरेभ्यः नमामि, तेषां शौर्यं च श्रद्धापूर्वकं स्मरामि। अहं जयराम विप्लववर्याय धन्यवादम् अर्पयामि। सः राष्ट्रस्य समक्षं तादृशीमेकां घटनां समानीतवान् यस्याः चर्चा प्रभावपूर्णरीत्या नैवाभवत्। मम प्रियाः देशवासिनः, भारतस्य प्रत्येकं क्षेत्रे नगरे ग्रामे च स्वतन्त्रतायै संघर्षः पूर्णमनोयोगेन प्रवर्तितः। भारतभूमौ प्रत्येकं कोणे एतादृशैः महद्योद्धृभिः वीराङ्गनाभिः च जन्म प्राप्तम्। तैः राष्ट्राय आत्मनो जीवनं समर्पितम्। अतः इदम् अत्यन्तं महत्वपूर्णमस्ति यदस्मभ्यं विहितान् तेषां संघर्षान् तत्सम्बद्ध स्मृतिः च वयं संरक्षेम। एतदर्थं तेषां विषये लिखित्वा वयम् अस्माकं भावी सन्ततिभ्यः हुतात्मनां स्मृतिः संरक्षेम। अहं सर्वेषां देशवासिनां विशेषतया च यूनाम् आह्वानं करोमि यत् देशस्य स्वतन्त्रता सैनिकानां विषये, स्वतन्त्रतया सम्बद्ध घटनानां च विषये ते नूनं लिखन्तु। निजक्षेत्रे स्वतन्त्रता संग्रामस्य कालेन सम्बद्धानां वीरगाथानां च विषये पुस्तकानि लिखन्तु। सम्प्रति यदा भारतं निज स्वतन्त्रतायाः 75तमं वर्षम् आमानयिष्यति तदा भवतां लेखनमिदं स्वतन्त्रतायाः नायकान् प्रति उत्तम श्रद्धाञ्जलित्वेन भविता। युवलेखकेभ्यः भारतं 75 वर्षाणि इत्यस्य कृते एका प्राथमिक प्रयासरूपा योजना प्रारभ्यते। अनया समेषां राज्यानां भाषाणां च युवलेखकाः प्रोत्साहनं प्राप्स्यन्ति। देशे बृहत् संख्यायाम् एतादृश विषयेषु लेखितुकामाः लेखकाः निर्मास्यन्ते, येषां भारतीय रिक्त विषये संस्कृतौ च गहनाध्ययनं भविष्यति। अस्माभिः एतादृश नवोन्मेषशाली प्रतिभानां पूर्णं साहाय्यं कर्तव्यम्। अनेन भावी दिशा निर्धारकाणां, विचारकाणां, नीति निर्मातॄणां च वर्गोऽपि निर्मास्यते। अहं निज युव सहयोगिनः अस्मिन् पदक्षेपे आत्मानं संयोजयितुं, स्वीय साहित्यिक कौशलं च अधिकाधिकम् उपयोक्तुम् आमन्त्रयामि। अनेन सम्बद्धं विवरणं शिक्षा मंत्रालयस्य अन्तर्जालीय वाहिनी फलकात् प्राप्तुं शक्यते। मम प्रियाः देशवासिनः, मन की बात कार्यक्रमे श्रोतृभ्यः किं रोचते इति तु भवन्तः एव भद्रतरं जानन्ति। परं मह्यं मन की बात कार्यक्रमे सर्वाधिकं यत् रोचते तदस्ति अहं सुबहु ज्ञातुं शिक्षितुं च अवसरं प्राप्नोमि। एक प्रकारेण परोक्ष रूपेण च भवद्भिः सर्वैः सह संवादावसरो लभ्यते। केषांचित् प्रयासः, कस्यचित् विश्वासः, कस्यचित् च देशाय समर्पण भावः, सर्वमेतत् मह्यं प्रेरयति, मयि ऊर्जां च संचारयति। हैदराबादस्य बोयिनपल्ली क्षेत्रे एका स्थानीया शाकान्न विपणी कथं नैजं दायित्वं निर्वहति इदं पठित्वा मया आनंद संदोहः अनुभूतः। अस्माभिः दृष्टं यत् शाकान्न विपणीषु बहुविधैः कारणैः शाकान्नं दूषितं भवति। इदं शाकान्नं च इतस्ततः प्रसृतं भवति, अवकरं च प्रसारयति। परं बोयनपल्ली क्षेत्रस्य शाकान्न विपण्या निश्चितं यत् प्रतिदिनम् अवशिष्टं शाकान्नम् एवमेव इतस्ततः न प्रक्षेपणीयम्। शाकान्न विपणी संबद्ध जनैः
निर्धारितं यद् अनेन अवशिष्टेन शाकान्नेन विद्युत् निर्माणं कर्तव्यम्। अवशिष्ट शाकेभ्यः विद्युत् निर्माण विषये कदाचिदेव भवता श्रुतं स्यात्। इयमेवास्ति नवाचारस्य शक्तिः। अद्य बोयिनपल्ली क्षेत्रस्य शाकान्न विपण्यां पूर्वं यदवशिष्टमासीत् तेन सम्पद्रक्षणं विधीयते। इयमेवास्ति अवकरात् कञ्चन निर्माणस्य यात्रा। तत्र प्रतिदिनं 10 टन परिमितः अवकरः जायते। सः अवकरः एकस्मिन् संयन्त्रे संस्थाप्यते। ततः अवकरात् प्रतिदिनं 500 यूनिट् मितं विद्युत् निर्माणं भवति। अथ च आहत्य 30 किलो परिमितं जैवेन्धनमपि निर्मीयते। अनया विद्युदा एव शाकान्न विपण्यां प्रकाशो भवति तथा च जैवेन्धनं भवति। तेन च शाकान्न विपण्याः आहार निलये भोजनं निर्मीयते। अप्यस्ति प्रशस्यः प्रयासोऽयं ननु। एवमेव प्रसंगः हरियाणा राज्यस्य पंचकुला जनपदस्य बड़ौत ग्राम पंचायतेनापि कृतः। अस्मिन् पंचायत क्षेत्रे जलनिकास समस्या आसीत्। एतस्मात् कारणात् दूषितं जलम् इतस्ततः प्रसरति स्म, रोगान् च जनयति स्म। परं च बड़ौतवासिभिः निश्चितं यत् दूषित जलादपि सम्पद्रक्षण प्रयोगं करिष्यामः इति। ग्राम पंचायतेन संपूर्ण ग्रामस्य जलम् एकत्रितं कृत्वा निर्मलीकरणम् आरब्धम्। इदानीं निर्मलं जलं कृषकैः सेचन कार्येषु उपयुज्यते। अर्थात् प्रदूषणात् अस्वच्छतायाः रोगेभ्यश्च मुक्तिः अपि युगपदेव कृषि सेचनमपि। सखायः पर्यावरण संरक्षणेन कथम् आय स्रोतांस्यपि उद्घाटितानि भवन्ति एतस्य एकम् उदाहरणम् अरुणाचलस्य तवांग क्षेत्रे अपि दृश्यते। अरुणाचलस्य अस्मिन् पार्वत्य क्षेत्रे शीतर्तौ मॉन्शुगु नामकः कर्गदः उत्पाद्यते। कर्गदमेनम् अत्रत्याः स्थानीयाः शुगुशेंग इति नामकेन पादपवल्कलेन कल्पयन्ति। एतत् कृते वृक्षच्छेदनस्य आवश्यकता न भवति। अस्य निर्माणे च कस्यचित् रसायनस्य प्रयोगोऽपि नैव विधीयते। एवम् अयं कर्गदः पर्यावरणेन साकं स्वास्थ्यस्यापि कृते सुरक्षितो भवति। कस्मिंश्चित् समये अस्य कर्गदस्य निर्यातः भवति स्म, परम् अधुना कर्गदानां प्रभूतोत्पादन कारणेन एषा स्थानीयकला विलुप्तप्राया सञ्जाता। साम्प्रतम् एकेन स्थानीय सामाजिक कार्यकर्त्रा गोम्बू इत्यनेन अस्याः कलायाः पुनरुज्जीवनाय प्रयासः आरब्धः। अनेन अत्रत्येभ्यः आदिवासिजनेभ्यः जीविकापि लभ्यते। अन्यमेकं वृत्तं मया केरलविषयेपि श्रुतं यद्धि अस्मास्वपि दायित्वभावं जनयति। केरलस्य कोट्टायम क्षेत्रे दिव्याङ्गवृद्धः NS राजप्पनवर्यः वसति। वर्यः राजप्पनः पक्षाघातकारणेन चलने असमर्थः, परम् एतेन स्वच्छतां प्रति समर्पणे तस्य काचिदपि शिथिलता न दृश्यते। असौ विगतानेक वर्षेभ्यः समीपवर्तिनं वेम्बनाड जलाशयं गच्छति। तस्मिन् क्षिप्ताः च कृतककूपीः बहिः आनयति। क्षणं चिन्तयन्तु राजप्पन महोदयस्य विचाराः कियत् उन्नताः सन्ति। अस्माभिरपि राजप्पन महोदयस्य उत्प्रेरणेन स्वच्छतायाः कृते स्वीयं यावत् संभवं योगदानं नूनं कर्तव्यम्। प्रियाः देशवासिनः, कतिपयेभ्यः दिनेभ्यः प्राक् भवद्भिः दृष्टं स्यात् यत् अमेरिका देशस्य सैन् फ्रान्सिस्कोतः बेंगलुरुं यावत् एकस्याः अजस्रवायुसेवायाः सञ्चालनं भारतस्य 4 महिला विमानचालिकाभिः सम्पादितम्। 10,000 किलोमीटर मितां यात्रां विधाय विमान सेवा एषा 200 यात्रिभिः साकं भारतम् आगता। भवद्भिः वर्षेऽस्मिन् गणतन्त्र दिवसीय सामूहिक प्रयाणेऽपि दृष्टं स्यात् यत् वायुसेनानां महिला विमानचालिकाभ्याम् इतिहासो विरचितः। क्षेत्रं तु किञ्चिदपि भवेत्, देशस्य महिलानां सहभागिता सर्वत्रैव अभिवर्धते। परं वयम् अनुभवामः यत् देशस्य ग्रामीण क्षेत्रेषु भूयमानानाम् एतादृक् परिवर्तनानां चर्चा अल्पतरा भवति।
एतत् कृत्वा यदाहं मध्यप्रदेशस्य जबलपुरस्य एकं वृत्तम् अपश्यम् तावन्मया चिन्तितं यदस्य चर्चा तु मया मन की बात प्रसारणे अवश्यमेव कर्तव्या। एषा हि अतीव प्रेरणास्पदं वृत्तमस्ति। जबलपुरस्य चिचगांव क्षेत्रे कतिपय महिलाः तण्डुल यन्त्रालये दैनिकाधारेण वृत्तिम् अर्जयन्ति स्म। कोरोना महारोगेण यथा विश्वस्य प्रत्येकं जनः दुष्प्रभावितः तथैव एताः अपि जाताः। यन्त्रालये कार्यं निरुद्धं येन तासाम् आयः पिनद्धः। परमेताः निराशास्तु नैव जाताः, अपितु स्वकीयमेकं तण्डुल यन्त्रालयं स्थापयितुं ताभिः सङ्कल्पितम्। तासां यन्त्रालयः चापि स्वीयोपकरणानि विक्रेतुम् इच्छुकः आसीत्। महिलासु मीना राहंगडाले इत्यनया सर्वाभिः महिलाभिः सम्भूय स्वयं सहायता समूहः संघटितः। स्वीय संरक्षित धनेन च पुञ्जीनियोजनं सम्पादितम्। वाञ्छित धनस्य कृते आजीविका कार्यक्रमान्तर्गतं धनागारात् ऋणम् आदाय आत्मीयः यन्त्रालयः स्थापितः। एताः महिलाः साम्प्रतं स्वकीये तण्डुल यन्त्रालये कार्यं कुर्वन्ति। एतेषु दिनेषु यन्त्रालयेन प्रायेण 3 लाख रूप्यकाणां लाभः अर्जितः। एतल्लाभेन मीना महोदया प्रथमं धनागारस्य ऋणशोधने अनन्तरं च व्यापार संवर्धनाय सन्नद्धा वर्तते। कोरोना रोगेण उत्पादितासु विकट परिस्थितिषु देशस्य प्रत्येकमपि भागे एतादृशाः अद्भुत प्रयासाः सम्पादिताः। मम प्रियाः देशवासिनः, यद्यहं बुन्देलखण्ड विषये चर्चां करोमि तर्हि कीदृग्विधाः विषयाः मनसि समुद्भवन्ति। इतिहासोत्कण्ठिता जनाः एतत् क्षेत्रं झांसीराज्ञा लक्ष्मीबाई इत्यनया संयोजयिष्यन्ति। तत्रैव केचन जनाः सुन्दरं शान्तं च ओरछा विषयं चिन्तयिष्यन्ति। अन्ये च एतत् क्षेत्रस्य भीषण निदाघमपि स्मर्तुम् अर्हन्ति। परं विगत दिनेषु अत्र किञ्चित् विलक्षणम् उत्साहवर्धकं च सम्पाद्यते, यस्य विषये अस्माभिः अवश्यमेव ज्ञातव्यम्। गतदिवसेषु झांसी क्षेत्रे एकमासात्मकं स्ट्रॉबेरी फेस्टिवल इति मेलकम् आरब्धम्। एतत् श्रुत्वा प्रत्येकमपि बुन्देलखण्डे स्ट्रॉबेरी इति चिन्तयन् नूनम् आश्चर्यम् अनुभविष्यति। परम इदमेव साम्प्रतं सत्यमस्ति। बुन्देलखण्डे अधुना स्ट्रॉबेरी फलानाम् उत्पादनाकर्षणं वर्धमानमस्ति। अस्मिन् परिवर्तने झांसी पुत्र्या गुरलीन चावला इत्यनया महती भूमिका निर्व्यूढास्ति। विधि छात्रया गुरलीनेन प्रथमं स्वीयगृहे तदनु च क्षेत्रेषु स्ट्रॉबेरी उत्पादनस्य सफल प्रयोगेन विश्वासः उत्पादितः यद् अस्मिन् क्षेत्रेपि एतत् सम्भवमस्ति इति। झांस्याः स्ट्रॉबेरी फेस्टिवल इति मेलकं स्टे एट होम इति सन्दर्भे आधारितमस्ति। एतन्माध्यमेन कृषकाः युवजनाश्च स्वीयगृहपृष्ठेषु छदिषु गृहोपरि उद्यानेषु च स्ट्रॉबेरी उत्पादनाय प्रोत्साहिताः जायन्ते। नूतन प्रविधीनां साहाय्येन देशस्य अन्य भागेष्वपि एतादृक् प्रयासाः सम्पाद्यमानाः सन्ति, येन स्ट्रॉबेरी फलं यद्धि पार्वत्य क्षेत्राणाम् अभिज्ञानम् अवर्तत, साम्प्रतं कच्छ क्षेत्रस्य सिकतास्वपि उत्पाद्यते। कृषकेभ्यः चार्थलाभम् अभिवर्धयन्ति। सखायाः स्ट्रॉबेरी फेस्टिवल सदृशाः प्रयोगाः नवाचार भावं तु प्रदर्शयन्ति, युगपदेव प्रदर्शयन्ति यद् अस्माकं देशे कृषि क्षेत्रमपि केन प्रकारेण नूतनं प्रविधिं स्वीकरोति। सखायः कृषि क्षेत्रम् आधुनिकं कर्तुं सर्वकारः प्रतिबद्धः। एतस्य च कृते अनेके निर्णयाः आचरिताः। सर्वकारस्य एतादृक् प्रयासाः अनागतेऽपि सम्प्रवर्तिताः भवितारः। मम प्रियाः देशवासिनः, कतिपयदिनपूर्वं मया एकं चलद्दृश्याङ्कनं वीक्षितम्। चलच्चित्रमिदं पश्चिम बंगालस्य पश्चिमीय मिदनापुर स्थितस्य नया पिंगला ग्रामस्य चित्रकारस्य सरमुद्दीनस्य आसीत्। असौ प्रसन्नतां प्रकटयति स्म यत् रामायणाधृतं तस्य चित्रं 2 लाख रूप्यकमूल्येन विक्रीतम्। एतेन तस्य ग्रामजनाः अपि अति प्रसन्नाः अभवन्। चलच्चित्रदर्शनानन्तरम् अहं तस्मिन् विषये
अधिकतरं ज्ञातुम् उत्सुकः अभवम्। अस्मिन् क्रमे मया पश्चिम बंगाल संबद्धा प्रशंसार्हा एका परंपरा अभिज्ञाता या भवद्भिः साकमत्र संविभाज्यते। पर्यटन मंत्रालयस्य स्थानीय कार्यालयेन मासारम्भे एव बंगालस्य ग्रामेषु इनक्रेडिबल इंडिया वीकेंड गेटवे इत्यस्य आयोजनं विहितम्। अस्यान्तर्गतं पश्चिम मिदनापुर, बांकुरा, बीरभूम, पुरुलिया, पूर्व वर्धमान इति क्षेत्राणां हस्तशिल्पकारैः प्रेक्षकाणां कृते हस्तशिल्प कार्यशालाः आयोजिताः। अहं सूचितोऽस्मि यत् अस्मिन् आयोजने हस्तकलोत्पादानां विक्रयेण या राशिः अर्जिता सा हि शिल्पकारेभ्यः उत्साहप्रदास्ति। अखिलदेशे अन्येऽपि जनाः अस्माकं कला संपदां लोकप्रियां कर्तुं प्रयतन्ते। एतेषु ओडिशा राज्यस्य राउरकेला निवासिनी भाग्यश्री साहुः अप्यस्ति। अपरतस्तु एषा आभियान्त्रिक छात्रास्ति, परं विगतेषु मासेषु अनया पट्टचित्रकलायाः अभ्यासः आरब्धः, नैपुण्यं च अधिगतम्। एतत् कलायाः प्रयोगः तया सॉफ्ट स्टोन इत्येतेषु कृतः। स्वीय महाविद्यालयस्य गमनागमन प्रसंगेषु तया प्रस्तराः संगृहीताः, स्वच्छीकृत्य च एतेषु पट्टचित्रकलायाः अभ्यासः आरब्धः। असौ चित्रित प्रस्तरान् स्वीय मित्रेभ्यः उपहाररूपेण ददाति स्म। सञ्चाररोधकाले सा कूपीष्वपि चित्राङ्कनम् आरभत। साम्प्रतं तु असौ एतत् कलाविषये कार्यशालानाम् आयोजनं करोति। कतिपयदिनेभ्यः प्राक् सुभाष महाभागस्य जयन्त्यवसरे तया पाषाणचित्राणां माध्यमेन एव अद्भुत श्रद्धाञ्जलयः समर्पिताः। अहं तस्यै अनागत प्रयासानां कृते शुभकामनाः व्याहरामि। चित्राणां वर्णानां च माध्यमेन नवाचाराणाम् अपरिमित संभावनाः वर्तन्ते। झारखण्डस्य दुमका क्षेत्रे विधीयमानस्य एतादृक् प्रयासस्य विषये अहं सूचितोऽस्मि। अत्र माध्यमिक विद्यालयस्य प्रधानाचार्येण बालानां पठनाधिगमनाय च ग्रामस्य भित्तिषु एव आंग्ल हिंदी भाषयोः अक्षराणि चित्रितानि। एतेन ग्रामीण बालाः अतिशयं लाभम् अधिगच्छन्ति। अहम् एतेषां सर्वेषामपि महानुभावानाम् अभिनन्दनं करोमि ये एतादृक् प्रयासेषु संवलिताः सन्ति। मम प्रियाः देशवासिनः, भारतात् सहस्राधिक किलोमीटर दूरं महासागराणां महाद्वीपानां च पारम् एकं चिली नामकः देशः अस्ति। भारतात् चिली गमनाय बहुकालः अपेक्षते, परं भारतीय संस्कृत्या गन्धः तत्र पूर्वमेव प्रसरितोऽस्ति। एतत् कारणेन अत्र योग विद्या अतीव लोकप्रिया वर्तते। भवन्तः एतत् ज्ञात्वा प्रसन्नाः भविष्यन्ति यत् चिली देशस्य राजधान्यां सेंटियागो नगरे 30 अधिकाः योग विद्यालयाः प्रचलन्ति। चिली देशे अन्ताराष्ट्रिक योग दिवसः अतीवोत्साहेन मान्यते। तत्रत्ये हाउस ऑफ डेप्यूटीज सदने योग दिवसम् आलक्ष्य उल्लासपूर्णः परिवेशः जायते। कोरोना काले रोग प्रतिरोधक क्षमतायाः महत्वं, तस्य च कृते योगस्य क्षमताम् आलक्ष्य चिलीवासिनः एतद् विज्ञानम् अधिकतरम् आमनन्ति। तत्रत्य कांग्रेस इति संसदा एकः प्रस्तावः अधिगतः। सर्वकारेण नवंबर मासस्य 4 दिनाङ्कः राष्ट्रिय योग दिवसत्वेन अंगीकृतः। भवन्तः चिन्तयिष्यन्ति यत् कथं नवंबर मासस्य 4 दिवसः। वस्तुतः 1962 तमे वर्षे एतस्मिन्नेव दिने हौजे राफाल एस्ट्राडा महाभागेन चिली देशस्य प्रथमं योग संस्थानं स्थापितमासीत्। अत्रैव नवंबर मासस्य 4 दिनाङ्के योग दिवसस्य घोषणया एस्ट्राडा महोदयाय श्रद्धाञ्जलि अर्पितः। चिली संसदा संपादिता एषा घोषणा प्रत्येकं भारतीयं गर्वेण आपूरयति। चिली देशस्य संसत् संबद्धम् अन्यमेकं वृत्तं भवद्भ्यः सकौतुकं भविष्यति। अत्रत्यस्य उपराष्ट्रपतेर्नाम रवीन्द्रनाथ क्विंटेरॉस अस्ति। तस्य नाम विश्वगुरुणा टैगोर महाभागेन प्रेरितं सत् निर्धारितम्।
मम प्रियाः देशवासिनः, माई गोव इत्यस्मिन् पटले महाराष्ट्रे जालना जनपदस्य डॉक्टर स्वप्निल मंत्री अथ च केरले पलक्कड जनपदस्य प्रहलाद राजगोपालन आग्रहं कृतवन्तो यदहं मन की बात कार्यक्रमे मार्ग सुरक्षा विषये वदेयम्। एतन्मासस्य अर्थात् जान्युआरी मासस्य 18 दिनाङ्कतः फेब्रुआरी मासस्य 17 दिनाङ्कं यावत् अस्माकं देशः मार्ग सुरक्षा मासम् अर्थात् रोड सेफ्टी मंथ इत्यपि आचरन् अस्ति। मार्ग दुर्घटनाः सम्प्रति न केवलम् अस्माकं देशे अपितु विश्वस्मिन् विश्वे चिन्ता विषयः। अद्य भारते मार्ग सुरक्षायै प्रशासनेन सह व्यक्तिगत सामूहिक स्तरेषु विभिन्न प्रकारकाः प्रयासाः विधीयन्ते। जीवन रक्षायै एते प्रयासाः अस्माभिः सर्वैः सक्रियैः अनुपालनीयाः। सखायः भवद्भिः अवधानं कृतं स्यात् बॉर्डर रोड ऑर्गेनाइजेशन इति सीमा मार्ग संगठनं यान् मार्गान् निर्माति ततः गमन समये इनोवेटिव स्लोगन्स इति अभिनव घोषवाक्यानि दृष्टिपथि आयान्ति। दिस इज हाईवे नॉट रनवे वा बी मिस्टर लेट देन लेट मिस्टर। एतानि घोषवाक्यानि मार्गे जनान् सावधानान् कर्तुं प्रभावं जनयन्ति। इदानीं भवन्तः अपि एतादृशानि अभिनव घोषवाक्यानि ग्राहक सूक्तिः वा माई गोव इत्यत्र प्रेषयितुं शक्नुवन्ति। भवताम् उत्तमानि घोषवाक्यानि अपि अस्मै अभियानाय उपयोक्ष्यन्ते। सखायः मार्ग सुरक्षा विषये संवादं कुर्वन् अहं नमो ऐप इति प्रकल्पे कोलकातायाः अपर्णा दास महोदयायाः एकस्य सन्देशस्य चर्चां कर्तुं वाञ्छामि। अपर्णा महोदयया फास्टैग प्रोग्राम इत्यस्मिन् विषये संवादं कर्तुं परामृष्टमस्ति। तस्याः कथनम् अस्ति यत् फास्टैग प्रोग्राम इत्यनेन यात्रायाः अनुभवः परिवर्तितः। अनेन समयरक्षणं तु भवत्येव। सहैव टोल प्लाजा इति कर समर्पण केन्द्रे प्रतीक्षाकरणं रोक्क धन प्रदानम् इत्यादि समस्याः समाप्ताः भवन्ति। अपर्णा महोदयायाः कथनं सम्यगेव। पूर्वम् अस्माकं टोल प्लाजा इति कर समर्पण केन्द्रे एकं यानं प्रायः 7 तः 8 मिनिट् मितकालं यावत् यापयति स्म। परं फास्टैग इति द्रुतपत्रकस्य आगमनानन्तरम् एषः कालः न्यूनीभूय निमेषद्वयं वा यावत् जातः। प्रतीक्षा समये न्यूनता आगता इति कारणेन वाहनानाम् इन्धनानि रक्षितानि भवन्ति। अनेन देशवासिनां प्रायः 21 कोटि रूप्यकाणि रक्षितानि इत्यनुमीयते। अर्थात् धनस्य रक्षणमपि समयस्य च। अहं सर्वान् आग्रहं करोमि यत् दिग्निर्देशान् पालयन्तः स्वावधानं कुर्वन्तु अथ च अन्येषां जीवनं रक्षन्तु। मम प्रियाः देशवासिनः, अस्माकं परम्परायां कथितमस्ति जलबिन्दु निपातेन क्रमशः पूर्यते घटः। अर्थात् एकेन एकेन च बिन्दुना घटः पूर्णः भवति। अस्माकं प्रत्येकं प्रयासेन एव अस्मदीयाः संकल्पाः सिद्धाः भवन्ति। अतः 21अधिक-2000 वर्षस्य आरम्भः यैः लक्ष्यैः अस्माभिः कृतः तानि लक्ष्याणि अस्माभिः मिलित्वा पूरणीयानि। तर्हि आयान्तु वयं सर्वे मिलित्वा अमुं वर्षं सार्थकं कर्तुं पदक्षेपं कुर्मः। भवन्तः स्वे सन्देशान् निज विचारान् च अवश्यं प्रेषयन्तु। आगामिनि मासे वयं पुनः मेलिष्यामः इति प्रस्थानं कुर्मः पुनर्मेलनाय।